ओं श्री महागणाधिपतये नमः। श्री महासरस्वत्यै नमः। श्री गुरुभ्यो नमः। हरिः ओं। ओं अस्य श्री किरातवाराहि स्तोत्र महामन्त्रस्य दूर्वासो भगवान् ऋषिः अनुष्टुप् छन्दः। श्री किरातवाराहि मुद्रारूपिणी देवता। हुं बीजं रं शक्तिः क्लीं कीलकं मम सर्वशत्रुक्षयार्थं श्री किरातवाराहि स्तोत्रजपे विनियोगः। ओं उग्ररूपा महादेवीं शत्रुनाशनतत्परां क्रूरां किरातवाराहीं वन्देऽहं कार्यसिद्धये। स्वापहीनां मदालस्यामप्रमत्तामतामसीं दंष्ट्राकरालवदनां विकृतास्यां महारवाम् ऊर्ध्वकेशीमुग्रधरां सोमसूर्याग्निलोचनां लोचनाग्निस्फुलिङ्गाद्यैर्भस्मीकृत्वा जगत्त्रयं मोदयन्ती मट्टहासैर्मुहुर्मुहुः खड्गञ्च मुसलञ्चैव पाशं शोणितपात्रकं दधतीं पञ्चशाखैश्वैः स्वर्णाभरणभूषितां गुञ्जामालां शङ्खमालां नानारत्नविभूषितां वैरिपत्नीकण्ठसूत्रच्छेदनक्षुररूपिणीं क्रोधदत्तां प्रजाहन्तृक्षुरुकेवस्थितां सदा चितरम्भोरुयुगलां रिपुसंहारताण्डवीं रुद्रशक्तिं परां व्यक्तामीश्वरीं परदेवतां विभज्य कण्ठदंष्ट्राभ्यां पिबन्तीमसृजं रिपोः गोकण्ठमिव शार्दूलो गजकण्ठं यथा हरिः कपोतायाश्च वाराहि पतत्यसनया रिपौ सर्वशत्रुञ्च शुष्यन्ति कम्पन्ति सर्वव्याधयः विधुविष्णुशिवेन्द्राद्या मृत्युभीतिपरायणाः एवं जगत्त्रयक्षोभ कारकक्रोधसंयुतां साधकानां पुरस्थित्वा प्रवदन्तीं मुहुर्मुहुः प्रचरन्ति भक्षयामि तपस्साधकते रिपून् तेऽपि यानो ब्रह्मजिह्वा शत्रुमारणतत्परां त्वगश्रुग्मां समेदोऽस्थि मज्जाशुक्लानि सर्वदा भक्षयन्तीं भक्तशत्रो रचिरात् प्राणहारिणीम् एवं विधां महादेवीं याचेऽहं शत्रुपीडनं शत्रुनाशनरूपाणि कर्माणि कुरु पञ्चमे सर्वशत्रुविनाशार्थं त्वामहं शरणं गतः तस्मादवश्यं शत्रूणां वाराहि कुरु नाशनं पातुमिच्छामि वाराहि देवि त्वं रिपुकर्मतः मारयासु महादेवी तत्कथां तेन कर्मणा आपतः शत्रुभूताय ग्रहोत्था राजकाश्च याः नानाविधाश्च वाराहि स्तम्भयासु निरन्तरं शत्रुग्रामगृहान् देशान् राष्ट्रान्यपि च सर्वदा उच्चाटयासु वाराहि मृगवत्प्रमथासुतान् अमुकामुकसंज्ञाश्च शत्रूणां च परस्परं विद्वेषय महादेवी कुर्वन्तं मे प्रयोजनं यथा नश्यन्ति रिपवस्तथा विद्वेषनं कुरु यस्मिन् काले रिपुस्तम्भं भक्षणाय समर्पितम् इदानीमेव वाराहि भुङ्क्ष्वेदं कालमृत्युवत् मां दृष्ट्वा ये जना नित्यं विद्वेषन्ति हसन्ति च दूषयन्ति च निन्दन्ति वाराह्येतान् प्रमारय हन्तु ते मुसलशत्रून् असनेः पतनादिवा शत्रुदेहान् हलं तीक्ष्णं करोतु सकलीकृतान् हन्तु गात्राणि शत्रूणां दंष्ट्रा वाराहि ते शुभे सिंहदंष्ट्रैः पादनखैर्हत्वा शत्रून् सुदस्सहान् पादैर्निपीट्य शत्रूणां गात्राणि महिषो यथा तांस्ताडयन्ति शृङ्गाभ्यां रिपुं नाशय मेधुना विमुक्तैर्बहुभिर्वाक्यै रचिराच्छत्रुनाशनं कुरुवश्यं कुरु वाराहि भक्तवत्सले एतत्किरातवाराह्यं स्तोत्रमापन्निवारणं मारकं सर्वशत्रूणां सर्वाभीष्टफलप्रदं त्रिसन्ध्यं पठते यस्तु स्तोत्रोक्तफलमश्नुते मुसलेनाथ शत्रूंश्च मारयन्ति स्मरन्ति ये दार्क्ष्यारूढां सुवर्णाभां जपेत्तेषां न संशयः अचिराद्दुस्तरं साध्यं अस्तेनाकृष्यति यते एवं ध्यायेज्जपेद्देवी माकर्षणफलं लभेत् अश्वारूढां रक्तवर्णां रक्तवस्त्राद्यलङ्कृताम् एवं ध्यायेज्जपेद्देवीं जनवस्यमवाप्नुयात् दंष्ट्राधृतभुजां नित्यं
प्राणवायुं प्रयच्छति दूर्वास्यां संस्मरेत् देवीं भूलाभं यति बुद्धिमान् सकलेष्टार्धदा देवी साधकस्तत्र दुर्लभः इति श्रीकिरातवाराहि स्तोत्रं सम्पूर्णम्। ओं श्री महागणाधिपतये नमः। श्री महासरस्वत्यै नमः। श्री गुरुभ्यो नमः। हरिः ओम्। ओम् अस्य श्रीकिरातवाराहि स्तोत्रमहामन्त्रस्य दूर्वासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीकिरातवाराहि मुद्रारूपिणी देवता हुं बीजं रं शक्तिः क्लीं कीलकं मम सर्वशत्रुक्षयार्थं श्रीकिरातवाराहि स्तोत्रजपे विनियोगः। ॐ उग्ररूपां महादेवीं शत्रुनाशनतत्परां क्रूरां किरातवाराहीं वन्देऽहं कार्यसिद्धये स्वापहीनां मदालस्यामप्रमत्तामतामसीं दंष्ट्राकरालवदनां विकृतास्यां महारवाम् ऊर्ध्वकेशीमुग्रधरां सोमसूर्याग्निलोचनां लोचनाग्निस्फुलिङ्गाद्यैर्भस्मीकृत्वा जगत्त्रयं मोदयन्ती मट्टहासैर्मुहुर्मुहुः खड्गं च मुसलं चैव पाशं शोणितपात्रकं दधतीं पञ्चशाखैश्वैः स्वर्णाभरणभूषितां गुञ्जामालां शङ्खमालां नानारत्नविभूषितां वैरिपत्नीकण्ठसूत्रच्छेदनक्षुररूपिणीं क्रोधदत्तां प्रजाहन्तृक्षुरिकेवस्थितां सदा चितरम्भोरुयुगलां रिपुसंहारताण्डवीं रुद्रशक्तिं परां व्यक्तामीश्वरीं परदेवतां विभज्य कण्ठदंष्ट्राभ्यां पिबन्तीमसृजं रिपोः गोकण्ठमिव शार्दूलो गजकण्ठं यथा हरिः कपोतायाश्च वाराहि पतत्यसनया रिपौ सर्वशत्रुञ्च शुष्यन्ति कम्पन्ति सर्वव्याधयः विधिविष्णुशिवेन्द्राद्या मृत्युभीतिपरायणाः एवं जगत्त्रयक्षोभकारकक्रोधसंयुतां साधकानां पुरस्थित्वा प्रवदन्तीं मुहुर्मुहुः प्रचरन्ति भक्षयामि तपस्साधकते रिपून् तेऽपि यानो ब्रह्मजिह्वा शत्रुमारणतत्परां त्वगश्रुग्मां समेदोऽस्थि मज्जाशुक्लानि सर्वदा भक्षयन्तीं भक्तशत्रो रचिरात् प्राणहारिणीम् एवं विधां महादेवीं याचेऽहं शत्रुपीडनं शत्रुनाशनरूपाणि कर्माणि कुरु पञ्चमे सर्वशत्रुविनाशार्थं त्वामहं शरणं गतः तस्मादवश्यं शत्रूणां वाराहि कुरुनाशनं पातुमिच्छामि वाराहि देवि त्वं रिपुकर्मतः मारयासु महादेवी तत्कथां तेन कर्मणा आपतः शत्रुभूताय ग्रहोत्था राजकाश्च याः नानाविधाश्च वाराहि स्तम्भयासु निरन्तरं शत्रुग्रामगृहान् देशान् राष्ट्रान्यपि च सर्वदा उच्छाटयासु वाराहि मृगवत्प्रमथासुतान् अमुकामुकसंज्ञाश्च शत्रूणां च परस्परं विद्वेषय महादेवी कुर्वन्तं मे प्रयोजनं यथा नश्यन्ति रिपवस्तथा विद्वेषनं कुरु यस्मिन् काले रिपुस्तम्भं भक्षणाय समर्पितम् इदानीमेव वाराहि भुङ्क्ष्वेदं कालमृत्युवत् मां दृष्ट्वा ये जना नित्यं विद्वेषन्ति हसन्ति च दूषयन्ति च निन्दन्ति वाराह्येतान् प्रमारय हन्तु ते मुसलशत्रून् असनेः पतनादिव शत्रुदेहान् हलं तीक्ष्णं करोतु सकलीकृतान् हन्तु गात्राणि शत्रूणां दंष्ट्रा वाराहि ते शुभे सिंहदंष्ट्रैः पादनखैर्हत्वा शत्रून् सुतस्सहान् पादैर्निपीट्य शत्रूणां गात्राणि महिषो यथा तांस्ताडयन्ति शृङ्गाभ्यां रिपुं नाशय मेथुना विमुक्तैर्बहुभिर्वाक्यै रचिराच्छत्रुनाशनं कुरुवश्यं कुरु वाराहि भक्तवत्सले एतत्किरातवाराह्यं स्तोत्रमापन्निवारणं मारकं सर्वशत्रूणां सर्वाभीष्टफलप्रदं त्रिसन्ध्यं पठते यस्तु स्तोत्रोक्तफलमश्नुते मुसलेनाथ शत्रूंश्च मारयन्ति स्मरन्ति ये तार्क्ष्यारूढां सुवर्णाभां जपेत्तेषां न संशयः अचिराद्दुस्तरं साध्यं नस्तेनाकृष्य दीयते
एवं ध्यायेज्जपेद्देवी माकर्षणफलं लभेत् अश्वारूढां रक्तवर्णां रक्तवस्त्राद्यलङ्कृताम् एवं ध्यायेज्जपेद्देवीं जनवस्यमवाप्नुयात् दंष्ट्राधृतभुजां नित्यं प्राणवायुं प्रयच्छति दूर्वास्यां संस्मरेद्देवीं भूलाभं यति बुद्धिमान् सकलेष्टार्ददा देवी साधकस्तत्र दुर्लभः इति श्रीकिरातवाराहि स्तोत्रं सम्पूर्णम्। ओं श्री महागणाधिपतये नमः। श्री महासरस्वत्यै नमः। श्री गुरुभ्यो नमः। हरिः ओं। ओं अस्य श्रीकिरातवाराहि स्तोत्रमहामन्त्रस्य दूर्वासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीकिरातवाराहि मुद्रारूपिणी देवता हुं बीजं रं शक्तिः क्लीं कीलकं मम सर्वशत्रुक्षयार्थं श्रीकिरातवाराहि स्तोत्रजपे विनियोगः। ॐ उग्ररूपां महादेवीं शत्रुनाशनतत्परां क्रूरां किरातवाराहीं वन्देऽहं कार्यसिद्धये स्वापहीनां मदालस्यामप्रमत्तामतामसीं दंष्ट्राकरालवदनां विकृतास्यां महारवां ऊर्ध्वकेशीमुग्रधरां सोमसूर्याग्निलोचनां लोचनाग्निस्फुलिङ्गाद्यैर्भस्मीकृत्वा जगत्त्रयं मोदयन्ती मट्टहासैर्मुहुर्मुहुः खड्गं च मुसलं चैव पाशं शोणितपात्रकं दधतीं पञ्चशाखैश्वैः स्वर्णाभरणभूषितां गुञ्जामालां शङ्खमालां नानारत्नविभूषितां वैरिपत्नीकण्ठसूत्रच्छेदनक्षुररूपिणीं क्रोधदत्तां प्रजाहन्तृक्षुरिकेव स्थितां सदा चितरम्भोरुयुगलां रिपुसंहारताण्डवीं रुद्रशक्तिं परां व्यक्तामीश्वरीं परदेवतां विभज्य कण्ठदंष्ट्राभ्यां पिबन्तीमसृजं रिपोः गोकण्ठमिव शार्दूलो गजकण्ठं यथा हरिः कपोतायाश्च वाराहि पतत्यसनया रिपौ सर्वशत्रुञ्च शुष्यन्ति कम्पन्ति सर्वव्याधयः विधुविष्णुशिवेन्द्राद्या मृत्युभीतिपरायणाः एवं जगत्त्रयक्षोभकारकक्रोधसंयुतां साधकानां पुरस्थित्वा प्रवदन्तीं मुहुर्मुहुः प्रचरन्ति भक्षयामि तपस्साधकते रिपून् तेऽपि यानो ब्रह्मजिह्वा शत्रुमारणतत्परां त्वगश्रुग्मां समेदोऽस्थि मज्जाशुक्लानि सर्वदा भक्षयन्तीं भक्तशत्रो रचिरात् प्राणहारिणीम् एवं विधां महादेवीं याचेऽहं शत्रुपीडनं शत्रुनाशनरूपाणि कर्माणि कुरु पञ्चमे सर्वशत्रुविनाशार्थं त्वामहं शरणं गतः तस्मादवश्यं शत्रूणां वाराहि कुरु नाशनं पातुमिच्छामि वाराहि देवि त्वं रिपुकर्मतः मारयासु महादेवी तत्कथां तेन कर्मणा आपतः शत्रुभूताय ग्रहोत्था राजकाश्च याः नानाविधाश्च वाराहि स्तम्भयासु निरन्तरं शत्रुग्रामगृहान् देशान् राष्ट्रान्यपि च सर्वदा उच्चाटयासु वाराहि मृगवत्प्रमथासुतान् अमुकामुकसंज्ञाश्च शत्रूणां च परस्परं विद्वेषय महादेवी कुर्वन्तं मे प्रयोजनं यथा नश्यन्ति रिपवस्तथा विद्वेषनं कुरु यस्मिन् काले रिपुस्तम्भं भक्षणाय समर्पितम् इदानीमेव वाराहि भुङ्क्ष्वेदं कालमृत्युवत् मां दृष्ट्वा ये जना नित्यं विद्वेषन्ति हसन्ति च दूषयन्ति च निन्दन्ति वाराह्येतान् प्रमारय हन्तु ते मुसलशत्रून् असनेः पतनादिवा शत्रुदेहान् हलं तीक्ष्णं करोतु सकलीकृतान् हन्तु गात्राणि शत्रूणां दंष्ट्रा वाराहि ते शुभे सिंहदंष्ट्रैः पादनखैर्हत्वा शत्रून् सुतस्सहान् पादैर्निपीट्य शत्रूणां गात्राणि महिषो यथा तांस्ताडयन्ति शृङ्गाभ्यां रिपुं नाशय मेथुना किमुक्तैर्बहुभिर्वाक्यै रचिराच्छत्रुनाशनं कुरु वश्यं कुरु कुरु वाराहि भक्तवत्सले एतत्किरातवाराह्यं स्तोत्रमापन्निवारणं मारकं सर्वशत्रूणां सर्वाभीष्टफलप्रदं
त्रिसन्ध्यं पठते यस्तु स्तोत्रोक्तफलमश्नुते मुसलेनाथ शत्रूंश्च मारयन्ति स्मरन्ति ये तार्क्ष्यारूढां सुवर्णाभां जपेत्तेषां न संशयः अचिरादुस्तरं साध्यं नस्तेनाकृष्यति यते एवं ध्यायेज्जपेद्देवी माकर्षणफलं लभेत् अश्वारूढां रक्तवर्णां रक्तवस्त्राद्यलङ्कृताम् एवं ध्यायेज्जपेद्देवीं जनवस्यमवाप्नुयात् दंष्ट्राधृतभुजां नित्यं प्राणवायुं प्रयच्छति दूर्वास्यां संस्मरेद्देवीं भूलाभं यति बुद्धिमान् सकलेष्टार्धदा देवी साधकस्तत्र दुर्लभः इति श्रीकिरातवाराहि स्तोत्रं सम्पूर्णम्।